सभ्येन कृत्वा ॐ ब्रह्मादयो देवास्तर्पयताम्, ॐ गोतमया ऋषयास्तर्पयताम्, कण्ठी कृत्वा ॐ सनकादयो मनुष्यास्तर्पयताम्। अपसभ्यम् ॐ कव्यवाहनाय गादयो देवा पितृस्तर्पया। ॐ अस्मात् पितृ पितामह प्रपितामहामा समातृमहास्मान् मातृमही प्रपिता मातृमहीनां तर्पया तर्प्यत। ॐ राजलक्ष्मणस्य तर्प्यत। ॐ जन्मया दूषितं तोयं मले शरीरं सम्भवे तस्य पापस्य शुद्ध्यर्थं क्षमस्मे तदे तिलोदक। थोड़ा जल छिड़को मारे अपने ऊपर। ओम अग्नि दत्तार्थ जे जीवा जे जीवा दत्ता पुरे मम ओमो दत्ते तृप्यन्तो तृप्तः यन्तो परागति। तद् पुनः सूर्य अर्घ्यदान। ओम हि सूर्य साक्षान्तो तेजो राशे जगत्पते अनुकान्मयमागत्याख्यान अर्घ्यं दिवाकर। ओम संसारं पुरादर्शामित्यपुरुषाचारेष्वे ईश्वरे सर्वभूतानां श्रियम्। अथ गङ्गा पूजन। ॐ भगवती गङ्गायै नमः। पादयो पद्यं हस्तयोर्वर्गेयं मुखे आत्मनीयं सर्वाङ्गे सुस्नानीयं समर्पयामि। एष गन्धा इमे उषिताः इमानि पुष्पाणि समर्पयामि। नैवेद्यं निवेदयामि, तद प्रार्थयामि। वामहस्ते अक्षरान् पुष्पाणि धृत्वा ॐ आगच्छतु महाभाग समुद्रातरितो हृदा प्रवासं पुष्करं चैव विशाला दीर्घा कुरुक्षेत्रं प्रयागं पत्रकरणं मोदकं गङ्गा च यमुना चैव ब्रह्मपुत्रा सरस्वती गोदावरी कौमुदी चैव नन्दी जन्मवी तथा शत्रुषु पुष्करश्चैव शोणश्चैव महानदा तुङ्गभद्रा सिन्धुश्च परावस्तथैव च क्षिप्रा वेत्रवती चैव पुण्यो जम्बूनसनाशिनी विशाखा कौशिकी चैव नन्दी दुःखनाशिनी स्वर्णरेखा मही चैव भव्यं रुद्रमहालयं विष्णुपदं महातीर्थं गङ्गासागरसङ्गमम् अर्धतीर्थं महापुण्यं कुशावतथैव च। ॐ भगवती गङ्गायै नमः। ततः जलमध्ये होमः। ॐ वनरूपी।